श्रीनृसिंहमन्त्रराजपादस्तोत्रम्। पार्वत्युवाच मन्त्राणां परमं मन्त्रं गुह्यानां गुह्यमेव च। ब्रूहि मे नारसिंहस्य तत्त्वं मन्त्रस्य दुर्लभम्। शङ्कर उवाच वृत्तोत्फुल्लविशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्तविश्वाण्डं विष्णुमुग्रं नमाम्यहं। सर्वैरवध्यतां प्राप्तं सबलौघं दितेः नखाग्रैस्य कलीचक्रे यस्तं वीरं नमाम्यहम्। पदावश्चब्दपातालं मूर्धारे देविष्टत्रिविष्टपम्। भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहम्। ज्योतिं शर्केन्दुनक्षत्रज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहम्। सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्टं तं नृसिंहं नमाम्यहम्। यन्नामस्मरणाद्भीता भूतवेतालराक्षसः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम्। सर्वेः प्रियं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहम्। साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयेद्यस्तु मृत्युं नमाम्यहम्। नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखो नेखिलान् कामान् अश्नन्तं तं नमाम्यहम्। दासभूतस्वतः सर्वे ह्यात्मानः परमात्मनः अतो नेहमपि ते दासहिति मत्वा नमाम्यहम्। मत्वा नमाम्यहम्। मत्वा नमाम्यहम्। मत्वा नमाम्यहम्। मत्वा नमाम्यहम्। शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेत् तस्य श्रीविद्याडेत्ययुश्च वर्धते। इति श्रीशङ्करकृत श्रीनृसिंहं मन्त्रराजपदस्तोत्रम्। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम्। विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभम्
लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितम् काञ्चनसङ्काशं दीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः करुत्मता सविनयं स्तूयमानं मुदान्वितं स्वहृत्प्रबलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपि स्तम्भवासः फालं मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु हरिर्मुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पाक्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंह पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंह पातु मे भुजौ करौ मे देववरदो नृसिंह पातु सर्वतः हृदयं यो विसाद्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षवक्षः कुक्षिरिदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डतोडयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् ऊरूपनो भवः पातु जानुनी नररूपधृक् जङ्घे पाकुधराभारहर्तायोऽसौ नृकेसरी सुरराज्यपुरदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम् सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजो नग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान्
भगवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्याणां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूतविशापहरणं परं ब्रह्म राक्षसयक्षाणां दुरोत्सारणकारणम् भूर्जेवाताळपत्रेव कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वायः पते नियतो नरः सर्वमङ्गलमाङ्गल्यं मुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पतेच्छुद्धात्मनां नृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वारयभिमन्त्र च भाषयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु स तच्चाप्नोत्यसंशयम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तम् क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं हरन्तं वीक्षन्तं घूर्णयन्तं शरनिकरशतैर्दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनृसिंहकवचम्। ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं नृसिंहमहं भजे। अधस्तोत्रं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणम् नमामि ऋणमुक्तये। स्मरणात् सर्वपापखं शत्रुजविषनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरद श्रीशं दैत्येश्वरविदारणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदम् श्रीनृसिंहं
मुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा इति श्रीनृसिंहं महावीरं नमामि ऋणमुत्तने इति श्रीनृसिंहपुराणे ऋणमोचन श्रीनृसिंहस्तोत्रम् श्रीहर्यष्टकम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयायामपि संस्पृष्टो दहत्येव हि पावकः स गङ्गा स गया सेतुः स काशी स च पुष्करम् जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम् वाराणस्यां कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतं तेन येनोक्तं हरिरित्यक्षरद्वयम् पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषाणि हरिरित्यक्षरद्वयम् गवां कोटिसहस्राणि हेमकन्यासहस्रकम् दत्तं स्यात् तेन येनोक्तं हरिरित्यक्षरद्वयम् ऋग्वेदो यजुर्वेद सामवेदो हेऽप्यथर्वणः तस्तेन येनोक्तं हरिरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः नरमेधैस्तथैव च इष्टं स्यात् तेन येनोक्तं हरिरित्यक्षरद्वयम् प्राणः प्रयाणपाथेयं संसारव्याधिनाशनम् दुःखात्यन्तपरित्राणं हरिरित्यक्षरद्वयम् बद्धपरिकरस्तेन दोषाय गमनं प्रति सकृदुच्चारितं येन हरिरित्यक्षरद्वयम् हयष्टकमिदं पुण्यं प्रोतरुक्थाय यः पठेत् आयुष्यं बलमारोचं यशोवर्तिष्यामन् हयष्टकमिदं पुण्यं प्रोतरुक्थाय यः पठेत् आयुष्यं बलमारोग्यं यशोवर्तिष्यामन् प्रह्लादेन कृतं स्तोत्रं दुःखसोगणशोषणम् दटेन सरहो याकितुक्तष्टोऽहं प्रणमं कढम् विकिताह्लादकृता श्रीहव्यष्टकम् हरिष्टकम् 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 श्रुतीणामुत्तरं भागं वेगवत्यश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी तपनेन्द्वग्निनयनः तापानपचिनोतु नः तापनीयरहस्यानां सारकामासिका हरि आकण्ठमा
वितारातिं वेगोपकण्ठसङ्गाति मुक्तवैकुण्ठ बहुमतिमुपासे बन्धुमखिलस्य जन्तो बन्धुरपर्यङ्कबन्धरमणीयम् विषमविलोचनमीडे वेगवती पुलिनकेळि नरसिंहम् स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रिय पर्यङ्कस्थिरधारणा प्रकटित प्रत्यविमुखावस्थितिः प्रायेण प्रणिपेदुषः प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतादशेष जगतां कामासिका केसरी विकस्वरनखस्वरुक्षत हिरण्यवक्षस्थली निरर्गल विनिर्गल द्रुधिर सिन्धु सन्ध्यायिता अवन्तु मदनासिका मनुज पञ्चवक्त्रस्य माम् अहं प्रथमिकामिथः प्रकटिताः वा बाहवः सटापटलभीषणे सरभसट्टहासोद्भटे स्फुरत्क्रुधि परिस्फुटभ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटके सरिन्दनुजडिम्भ दत्तस्तना सरोजसदृशा दृशा व्यतिविशज्यते व्यजते त्वयि रक्षति रक्षकैः किमन्यैः स्त्वयि चारक्षति रक्षकैः किमन्यैः इति निश्चितधीः श्रयामि नित्यम् नृहरे वेगवती तटाश्रयं त्वाम् इत्थं स्तुतः सकृदिहाष्टभिरेशपद्यैः श्रीवेङ्कटेश रचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान् इति श्रीवेदान्तदेशिककृतं कामासिकाष्टकम्। लक्ष्मीकटाक्ष सरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसार घनसारपटीरवर्णं वन्दे कृपानिधिम् अहोबिलनारसिंहम्। आद्यन्तशून्यमजमव्ययमप्रमेयम् आदित्यचन्द्रशिखिलोचनमादिदेवम् अब्जामुखाब्ज मदलोलुकमत्तभृङ्गम् वन्दे कृपानिधिम् अहोबिलनारसिंहम्।
सुप्तौ रजतप्रतिभा जाता कटकात्यर्थसमर्था चेत् दुःखभयीते संसृतिरेषा निर्वृत्तिदाने निपुणा स्यात् चेतो भृङ्गभ्रमसि वृथा भज भज लक्ष्मी नरसिंहा नघपद सरसिज मकरन्दम् स्रक्चन्दनवनितादीन् विषयान् सुखदान् मत्वा तत्र विहरसे गन्धफली सदृशान् अनुते मे भोगानन्तरदुःखकृतः स्युः चेतो भ्रमसि वृथा भवबरुभूमौ विरसायाम् भज भज लक्ष्मी नरसिंहा नघपद सरसिज मकरन्दम् लक्ष्मीनृसिंहकरावलम्बस्तोत्रम् श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगमणिराजितपुण्यमूर्ते योगीश शश्वतशरण्यभवब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम् ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटिसंघट्टितां घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुहराजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारदावदहनाकर भीकरोरुज्ज्वालावळीभिरतिदग्धतनूरुहस्य त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारजालपतिथतस्य जगन्निवास सर्वेन्द्रियार्धबडिसाग्रझषोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारकूमपतिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषः सकलार्तिनाश प्राणप्रयाण भवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसर्पविषदिग्धमहोग्रतीव्रदंष्ट्राग्रकोटिपरिदष्टविनष्टमुहूर्तेः नागारिवाहनसुधाब्धिनिवास शौर्ये लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारवृक्षबीजमनन्तकर्मशाखायुतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितच्चकितः दयाळो लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसागरविशालकराळकाळनक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनि
चयोर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसागर निमज्जन मुह्यमानं दीनं विलोकय विभो करुणानिधे मां प्रह्लाद खेद परिहार परावतार लक्ष्मी नृसिंह मम देहि करावलम्बम् संसार घोर गहने चरतो मुरारे मारोग्रभीकर मृग प्रचुरार्दितस्य आर्तस्य मत्सर निदाघ सुदुःखितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् बद्ध्वा गले यमभटा बहुतर्जयन्त कर्षन्ति यत्र भवपाशशतैर्युतं माम् एकाकिनं परवशं चकितं दयाळो लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञ मधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम् एकेन चक्रमपरेण करेण शङ्खमन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभय पद्मचिह्नं लक्ष्मी नृसिंह मम देहि करावलम्बम् रथस्य वेहत विवेकवहाधवस्य कौरेर्दहामलिभिरिन्द्रियः पचेयेः मोहां भताय दुहरे विनिपादितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् प्रह्लादरागर पराशर पूपरीतकासानिभादवत पुण्डुमहं निवास भत्तामुरदिद परिपालल पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम् एकेन चक्रमपरेण करेण शङ्खमनियेन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभय पद्मचिह्नं लक्ष्मी नृसिंह मम देहि करावलम्बम् लङ्घस्य मे हृतदिदेशमहाधरस्य चोरैर्महाबलिभुरभिगरामहे यैः मोगान्धदारकुहरे विजुपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् प्रह्लादरालन पराशर पुंबरीर्जदाशादीथालवत पुङ्गमहं निदास हत्तादर परिपालन पारिगात लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्म्ये नृसिंह चरणाब्ज मधुरदृढ स्तोत्रोक्तो शुभकरं भुवि शङ्करीरो एतत्पथं किं मनुजा हरिधत्ति उक्कास्ते याङ्कि तत्पदसरोजमखण्डरूपम्